చంద్రాపీడా చ దురవదనాం సజలాభాంగలీలీలాం కుందేరాం కుసపరణతాం కుందలూ దూరవృంగాధేమదనచికి మాంసలం దీబయంతీ కాక్షి దాం కవికులగిరం కల్పవల్లేముషే कालाम्बोद प्रगरसुषमां गान्धिभिस्तर्जयन्ती कल्याणाम् उदयसरणे कल्पवल्ली कवीनां गन्धर्बारे प्रियशकसरी कल्मषाणां निघन्त्री काञ्चीदेशं तिलकयति सा काविकारुण्यशीमा उरी जदडे चादुरीं भूतरानां पादोजानां नयनयुकले वारिबन्ध्यं विधन्वन् कम्बाधीरे विगरधिरुसा मोहयन् मेघशैलीं गोखद्वेषं शिरसि कलयन् कोऽपि विद्याविशेषः काञ्चीलीलापरिचयवती काविता बिञ्चलक्ष्मीः జాట్యారణ్యే హూదవగసికా జన్మభూమికృపాయా మా గంధశ్రీ మధుర కవితాధురీ గోకిలా మార్గే భూయాన్మ నయనయ మాన్మదీ కిద్యా ఛే దుర్మాదమరతకమయో భక్తిభాజాంబవాబ్దీలా కువలయమయీ మాన్మదీ వై జయంతీ कांशीभूषा पशुपदीदृशां काभिकालाक्षनाली मत्कं दुःखं चितिलयतु ते मञ्जुला बाङ्कमाला व्यावृण्वाना कुवलयदलप्रक्रिया वैरमुद्रां व्यागुर्वाणा मनसि जमकाराजसाम्राजलक्ष्मी వికృతి రసికే కాంచీలీలాతిరే కాంక్షిత క్రియాశు దీక్షా దవనియమి బదీక్షాకటాక్షా కాబోే ససిరుశీతం కైదకం దర్శయంతి మధ్యే సౌదామిని మధులికాం మాలికాం రాజయంతి కంసారావంబి వికచమలే మంజుముల్లాసయంతీ కంబాదీరే విలసతి నవా కాబికారుుణ్యలక్ష్మీ చిత్రం చిత్రం నిజం మృదుదయా పర్శయన్ పల్లవాళీ పుంసా కామాన్ చనియతాం బువి చనయతూరయన్ పుణ్యభాజా జాతైలా नितेः स्वैरसञ्जारशीलः काङ्क्षे भूसा कलयतु शिवं कोऽपि चिन्तामणिर्मे जलत जलतनिकटे तत्र बन्धुगपुष्पं दस्मिन्मल्लि कुसुमशुषमां तत्र वीणानि नादं व्यावृण्वाना सुकृदलहरी काभिकाञ्जीनगर्यां ఐసా నీ సా కళయదితరా మైంద్రజాళం విలాసం ఆహారాం సమృదస సదసాం ఆశ్రయే ఆశ్రయ సాధకా ఆకాశోపర్యబిచకలయనాలయం తుంగమేషాం కంబాధీరే బిగరతితరాం కామధేను కవీనా మందస్మేరో రో మదన నిగమ ప్రక్రియా సంప్రదాయ ஆர்ிபூதை அவிரல ஆத்தலீலாவிலாசை ஆசாபூர்ணை அதிக்கசபலைரஞ்சிதூஜசிப்பை காந்தைலீலித்தபவன்காந்திக்கைவியசாரை காஸ்மியம் நக்கபலயதுச காமகோடிக்கடாஷை वन्दे धरणनयनैः अङ्गजीं वैजयन्तीम् आनन्दिन्यै निजपदजुषा मातकाञ्ची पुरायै आश्माकीनं हृतयमखिलैः आगमानां प्रभञ्जैः आरात्यायै स्पृहयति तरामादिमायै जनन्यै दूरं वासां त्रिदशसदसां दुःखसिन् दोषदरित्रं मोघस्वे उडारं क्रूरदाराशिवत्रं कम्बा धीरप्रणयिरविबिवर्णि दोत्यच्चरित्रम् सान्ध्यै शेवे साङ्करं दत्कलत्रम् कण्डीकृत्य प्रकृतिकुडिलं कडिमशं प्रादिपश्री चुण्डीरत्वम् నిజ బదృుషణం శూన్యత్రం దిశీ రాగతి విషయే స్వర్ణవృష్టి ప్రదా సండి కలయదీరీ చంద్రసూడాది సగృహీ భూరుషో మేరుదన్వాదృ कोने मदननिगमप्रभावं भो बवीरि यत्प्रीत्यैव त्रिजगदधि भो जृम्बते किम्बसानह कम्बादीरे धीरे स जयति महान् कच्चितो जो विशेषः धन्या धन्याकतिरिकिरां देविकामाक्षिकामं निन्द्यां विन्द्यात् सपदि जडदां कल्मसाधुन्निसन्धिं सात्त्वे मा त्वे रसमतुरतापञ्जिने मञ्जुरीदिहे वाणि वेणे जडिति वृणुदात् स्वर्दुनी स्पर्दिनी माम् यस्या वाडी हृदय गमलम कौशमे योगपाजाम यस्या बीडी सददसि करे माकरंदैहि యేడీ శ్రుతిబరీ చలన్మౌళిరత్నస్ కాంచీ సా సోమా భరణమీషి సాధేత్ కాంక్షిత సకల జగతీయ ధ్యానముత్రేకాం రాధి స్వరణశయో ఏకతానా సమి తాడంగోత్యన్మణిగణరు తామ్రకర్ణ ప్రదేశారుణ్యీదగే దను తాసి కి బాళ తందా తందీ ప్రకటనకరీ తందిందయై మందారాణం మదపరిణతి మనతి మందహాసై అంగూరాభ్యానసి జో అంగిదోరాగుస్భ్యాం అంధ కాంచీస్ఫురది జగతామాదిమా కి మాదాబ కుటుంబిని త్రిపుర సుందరీమిందిరాం புளிந்தபதி சுந்தரேம் திரிபுர பாரதி மாதங்குலநாயிகா மகிஷமர் மாத காம் பணந்தி விபுதோத்தமா காமாட்சி தே మహామునిమోనడీ మగిర్య కంబాతడీ కుడీరకవిహారి కుటిలబోధ సంహారితామి సకలదేహి స్వామిని కృదీస్యింగరీ మమ విభూతే శంకరీ జడా ప్రకృతి నిర్ధనా జనవిలోచనృందూదా నరాజన నివీక్షణం క్షణమవాభ్యకామాక్షి కామాక్షిదే वससो वसु मधुमाधुरीं प्रकटयन्दीभौरन्धरी विभूति सुविडम्बनां वपुषिमान्मदिं प्रगृह्यां घनस्तनतडस्फुटस्फुरितकुली सञ्जली कृधत्रिभुरशासना सु सुजनशीलतो वासना ऋषो सरणिमश्नुते मम गदानुकाञ्चीभुरे परा परमयोगिनां कृदयसित्कला पुष्कला हृदये सरे परगृहीत काञ्चीपुरी निरुढकरुणाचरी निखिल लोकरक्षाकरी मणपदवीयसी महागुणगण महागुणगणकरीयसी मम दृशोऽस्तु नेदीयसी धनेन रमामहे गलजनान्न सेवामहे न सा बलमयामहे भवभयान्न दूयामहे स्थिरां तनुमकेदरा किं च काञ्चीरत स्मरान्दकुडुम्बिने का शरणपल्लवो सुरा सुरापरिजना बभुर्मनसि जाय वैरायते द्रिविष्टपद् निदम्बिने कुशदडी च केली गिरीकिरसुरभयो बभस्तरुणिमा दरित्रस्य वा कडाक्ष शरणोक्षणं निबदितस्य कामाक्षि दे पवित्रय जघदत्रयिविबुधबोधजीवादुभिः पुरत्रय विमर्दिनः पुलहकञ्चुलिदायिभिः भवक्षय विसक्षणैः वी व्यसनमोक्षणै वीक्षणैः निरक्षरशिरोमणिं करुणयैव कामाक्षि माम् कथाकलितकेलनाः कदमिबाम्ब काञ्चीपुरे कलायमुकुलद्विसुभकदम्बपूर्णाङ्गुराः भयोदरबरालसा कविजने सुदेबन्धुराः मार्गे दृशोः ಅಸೋಧ್ಯಮಸಲೋದ್ಭವಂ ಹೃದಯನಂದನಂದೇಹಿ ಅನರ್ಗಮಾಂಚಿತ್ಕಿತ್ನ ಮುದೇನ ಸಮಲಂಕೃತೀ ಶಂಕರಾಂಗಸ್ತೀ ಕಾಶ್ಯ ಮನಸಂ ವ್ರಜತಿ ಬೇಡಿ ಕಾ್ರಮ ಪರಾಮೃದ ಜರೆ ಬ್ಲುಧ ಜಗದ ನಿತ್ಯಮಂದಸ್ ನೃಣಾಮರಮ ಸಂವಿಗಾತ್ಮಕ ಮಹತ್ प्रबरोषिता सततमेव काञ्चीपुरे ममान्महं महं मदी मनसि पादु माघेश्वरी त्वमेव सदि शण्डिका ध्वमसि देवी सामुण्डिका द्वमेव परमातृका द्वमवियोगिनीरूपिणी त्वमेव नी। किल साम्पवि द्वमविकामकोडिजया त्वमेव विजया द्वयी त्रिजगदम्बकिं प्रूमहे ಪರೇ ಜನನಿ ಪಾರ್ವತಿ ಪ್ರಣತ ಬಾಲಿ ಪ್ರಿಭ ಪ್ರದಾತ್ರಿ ಪರಮೇಶ್ವರಿ ತ್ರಿಜಗದಾಶ್ರಿತೆ ಶಾಶ್ವತ ತ್ರ್ಯಂಬಕುಡುಬಿ ತ್ರಿಪದ ಸಂಕಿಣಿ ದ್ರೀಕ್ಷಣೇ ತ್ರಿಶಕ್ತಿಮಯಿ ವೀಕ್ಷಣ ಮಯಿ ನಿ ದೇಹಿ ಕಾಕ್ಷಿ ದೇ मनो मधुकरोशवं विदधति मणिषाजुषां स्वयं प्रभवैकरी विभिन्न वेदि कालम्पिनी अगोसि सिरिता कृपा मधुरसेनकम्बा तडे सरात्सरवितायिनी चलति काभिचिन्मन्मञ्जरी कलावधि कला पृदोमुगुडसे लीलावधि सृहावति मघेश्वरे भुवनमोहने बार्श्वती प्रभावति रमे सदा मगितरूपशोभावती वरावदी परे सतां गुरुकृपाम्बुरातारावती द्वयैव जगदम्बया सूयते त्वयैव करुणा तद तदभिरक्षणं नेयते त्वयैव करकोभयानयनभावके हूयते द्वयैव किल कामया जगदि सन्ततं स्थीयते सराचरजगन्मयीं सकलहृण्मयीं चिन्मयें गुणत्रयमयीं जगत्त्रयमयीं त्रिधा मामये पराबरमयीं सदा दशदिशां निसहर्महीं परां सददसन्मयीं मनसि कामकोटिं भजे सदि जगदम्बिके घरकुडुम्बिनि वक्त्ररुषा जिगदशरदम्बुजे कनविडम्बिने केसरुसा परमवलम्बनं भव समातृत काञ्चीपुरे मम कदसंवितो जडिमडम्बरताण्डविनः भुवनजनने भूषाभूदचन्द्रे नमस्ते कलुषमनेकम्बादीरगेहे नमस्ते निखिलनिगमवेद्ये नित्यरूपे नमस्ते परशिवमयि पाषच्छेदहस्ते नमस्ते दमो विपिनदाविनं सततमेव काञ्चीपुरे विहाररसिका परा परमशं कडाक्षनिकलैर्दृढं हृतय दुष्टतन्दावलं चिरं नयतु मामकं त्रिपुरवैरिषीमन्दिनी वनत्काञ्ची लय जरे। चिरः कम्बा कम्बा वसदिरनुकम्बा जलनितिः गणश्यामा श्यामा कडिनकुशशीमा मनसि मे मृकाक्षी कामाक्षि हरनडनसाक्षि विहरतां साद स्मरविजयकोडी सादकानन्ददाडी मृतुकुनागणबेडी मुख्यकातम्बवाडी मोहिता मोहिताजाण्डकोडी परमशिववधूडी पादुमां कामकोडी इमं परवरप्रदं प्रकृतिबेसलम्बावनं परा परचिदाकृतिप्रकटनप्रदि भायितं स्तवं पठति निद्यता मनसि भावयन्नम्बिका जभैरलमलं मघैरधिकदेहशंशोषणैः ఇది సుది సదగం సంపూర్ణం శ్రీ పోచి పోచి